गोपिका जीवन स्मरणम् अथ पञ्चाशीतितमोऽध्यायः श्रीपादरायणि उवाच अथैकदात्मजौ प्राप्तौ कृतपादाभिवन्दनौ वसुदेवोऽपि नन्द्याखे प्रीत्या सङ्कर्षणाच्युतौ मुनीनां स वचः श्रुत्वा पुत्रजोः धाम सूचकम् तद्वीर्यै जातविश्रन्तः परिभाष्याद्यभाषते कृष्णकृष्णमहायोगिन् सङ्कर्षण सनातन जानीवामस्य यत्साक्षात् प्रधान पुरुषोपरौ यत्र येन यतो यस्यैयस्मीयद्यथा यदा स्यादिदम् भगवान् साक्षात् प्रधानपुरुषेश्वरः एतम् नानाविधम् विश्वम् आत्मसृष्टम् अथोक्षज अधोक्षज आत्मनानुत्र विश्याप्तम् प्राणो जीवो विपर्ष्यथे विपर्ष्यज गाग प्राणादीनाम् निःसृजौ विश्वविदाम् सक्तजो यः परस्यताः पारतन्त्र्याद्वी सादृश्या द्वजोश्चेष्टैव चेष्टताङ्गाम् कान्तिस्तेजगा प्रभा सप्ता चन्द्राग्निर्कार्क्षविद्युताम् यत्स्थैर्यम् दुभृताम् भूमिः वृत्तिर्गन्धोऽर्थतो भवानि तर्पणम् तर्पणम् प्राणनमपाम् देवनम् देवत्वम् ताच्च तद्रसः ओजस्सहो बलम् चेष्टा गतिर्वाजोः तवेश्वर दिशम् त्वमवकाशो दिशहाखम् स्फोटकाश्रयः नातो गोवर्षस्तमोङ्कारः आकृतीनाम् पृथक्कृतिः इन्द्रियम् चिन्द्रियाणाम् त्वम् देवाश्च तदनुग्रहः अवबोधो भवान् बुद्धिः जीवस्यानुस्मृतिः सतीः भूतानामसि भूतादिः इन्द्रियाणाम् च तेजसः वैकारिको गो विकल्पानाम् प्रधानम् अनुशायिनाम् नश्चरे नश्चरो नश्चरेष्वि नश्वरेष्वि व्यभावेषु तदसी त्वम् अनश्वरम् यथा द्रव्यविकारेषु द्रव्यमात्रम् निरूपितम् सत्त्वम् रजस्तमिति गुणः तद्वृत्तयश्च याः त्वय्यद्धा ब्रह्मणि पदे कल्पिता योगमागजा तस्याम् तस्मान्न सन्त्यभिभाव यैर्हि त्वयि विकल्पिताः त्वम् याम् तञ्चामीषु विकारेषु अन्यदा व्यावहारिकः गुणप्रवाह एतस्मिन् अबुधः त्वखिलात्मनः गतिम् सूक्ष्मावबोधेन संसरन्तिह कर्मभिः यदृच्छया नृताम् प्राप्य सुकल्पामि कदुर्लभ स्वार्थे प्रमत्तस्य वयः गतम् त्वम् मागजेश्वर असावकम् ममैवेते देहे चास्यान्वयादिषु स्नेहपाशिः निबध्नाति भवान् सर्वमिदम् जगत् युवाम् ननः सुतौ साक्षात् प्रधानपुरुषेश्वरौ भूभारे क्षत्रक्षपनगवतीर्णो तथा तत्ते गतो स्मरणमद्यपदारविन्दम् आपन्न संस्कृति भजापकमार्तबन्धो एतावतालमखम् इन्द्रियलालसेनैः मर्त्यात्मदृक्त्वदि परे यदपत्यबुद्धिः सूते गृहे ननु जगत् भवान् जगाद भवानचोनौ संयव्य इत्यनुयुगम् निजधर्मगुत्यैः नानातनोर्गगनवद् विजितज्जकासिः को वेद भूमन उरुगाय विभूतीमाजाम् श्रीसुक उवाच आकर्ण्येत्थम् पितुर्वाक्यम् भगवान् सत्त्वदर्शरः प्रत्यागे प्रश्रयानम् मग प्रकसन् शक्षणया गिरा श्रीभगवानुवाच वचोदगा समवीतार्थम् तातेजते उपमन्महे यन्नः पुत्रान् समुद्दिश्ये तत्त्वग्रामे उदाहृतकागा अहम् युगसहस्य यूयम् असावार्य इमे च द्वारकौघसः सर्वेऽप्येवम् यदुश्रेष्ठविवृश्यगा वदनाचरम् आत्माकेकः स्वयञ्चोति नित्योन्यो निर्गुणो गुणः निर्गुणो गुणैः आत्मसृष्टिः तत्कृतेषु भूतेषु बहु बहुधेयते कम् वायुर्ज्योतिरापो भूत् तत्कृतेषु यथाशयम् आविस्तिरोऽल्प भूर्येको नानात्तम् यात्यसावपि श्रीसुगवात् एवम् भगवता राजन् वसुदेव उदाहृतम् श्रुत्वा विनष्ट नानाथिः तूष्णीम् प्रीतमना अभूत् अपतत्र गुरुश्रेष्ठे देविः सर्वदेवता श्रुत्वा नीतम् गुरोः पुत्रम् आत्मजाभ्याम् सुविस्मिता कृष्णरामौ समाश्राव्ये पुत्राणि कंसविहंसितानि स्मरन्ती कृपणम् त्राह कैवल्यादष्टुलो वैक्लव्यादष्टुलोचना देवक्युवाच राम रामाप्रमेयात्मन् कृष्णयोगेश्वरेश्वर वेदाहम् वाम् विश्ववृदाम् ईश्वर ईश्वरावादिपूरुषौ कालविध्वस्तसत्त्वानाम् राज्ञाम् उच्छस्त्रवर्ति उच्छास्त्रवर्तिनाम् भूमिर्भाराजमाणानाम् अवतीर्णो किलाब्धिभिः
यंसाशा सभागेन विश्वत्पत्ति लजोदय पपंसि किल विश्वात्म्वाब्द्याहम गति गता चिरामृत सुताधानी गुरुणा कालचोदित आनीयतु पितृस्थना गुरव गुरदक्षिणा तथा वे कुत कर्मे काम युवाम योगेश्वरेश्वर भोजनाज हता पुत्रादे कामजे गे द्रष्टुमाहृताने गे ऋषिरुवाचे एवं संचोचितो मात्रान् रामकृष्णश्च भारता सुतलं संविविजुः योगमाजा उपाश्रितौ तस्मिन् प्रविष्टावुपलब्ध दैत्यराटि विश्वात्मदैवम् सुधरं तथात्मनः तद्दर्शनाक्लाद परिप्लुता सजगा सद्य समुत्थाय नाम संवजगा तजोः समानीय वनासनम् मुदा निविष्टजोस्तत्र महात्मनो तजोः दधार पादा ववनिज्य तच्चलम् सवृन्दे आब्रह्म पुनद्यदम् भुहे तमर्घजामासे सतौ बहुः विभूतिभिः महार्घवस्त्राभरणानुलेपनैः ताम्बूलदीपामृत दक्षणादिभिः सगोत्रदीप्तात्मसमर्पणेन स इन्द्रसेनो भगवत्पदाम्बुजम् भगवत्पदाम्बुजौ विभ्रन्मुगो प्रेम विभिन्न जातिजा उवाचकानन्द जलाकुलेक्षणगा प्रघृष्टरो मा नृपे गद्गदाक्षरम् बलिरुवाचे नमो नन्ताय बृहते नमः कृष्णाय वेदसे सांख्ययोग वितानाय ब्रह्मणे परमात्मने दर्शनम् त्वां हि भूतानाम् दुष्प्रापम् चात्रदुर्लभम् रजस्तम प्रभावानाम् यन्नः प्राप्तो यदृच्छजा दैत्यदानवगन्धर्वाः सिद्ध विद्याधरचारणाः यक्षरक्ष पिशाचाश्च भूत प्रमथ नायकाः विशुद्ध सत्त्वेधाम्न्यब्धा तहि शास्त्र शरीरिणी नित्यं निबद्ध वैरास्ते वयं चान्नी च तादृशाः केचनोद्बद्ध वैरेण भक्त्या केचन कामदगा नवधा सत्त्वसंरब्धः सन्निकृष्टा सुरासुरा सुरादयः इदमित्थमिति प्राजगा तव योगेश्वरेश्वरे न विदं चपि योगेशा योगमाजाङ्कृतो कुतो वयम् तन्न प्रसीदे निरपेक्ष विवृज्य युष्मत्पादारविन्द दिशणान्यगृहान्तकूपात् निष्क्रम्य विश्वशरणाम् नृपलब्धवृत्तिः शान्तो गोजथैक उत सर्वसखैश्चरामी साध्यस्मानीचितम् येने निष्पापान् कुरुण प्रभो पुमान् यच्छब्दजातिष्ठम् चोदनाय विमुच्यते ये श्री भगवानुवाचे आसन् मरीचेषट्पुत्रः ऊर्णाजाम् प्रथमेन्दरे देवाकम् जुग जगसुः वीक्ष्य सुताम् यपितुम् उद्यतम् तेनासुरीम् अगन् योनिमधुनान् अधुनावद्यकर्मणः हिरण्यकशिवोर्जाता नीतास्ते योगमागजा देविक्या उदरे जाता राजन् कंस विहिंसितः सा तान् शोचयात्मान् स्वांस्त इमे अध्यासते मुदिके इत एतानि प्रणेष्यामो मातृशोकापनुत्तजे तदशापादेवणिन मुक्ता लोकम् यास्यन्ति विज्जराः स्मरोद्गीतः परिशृङ्गः पतङ्गः क्षुद्रबुद्घणि षडिमे मत्प्रसादेन पुनर्यास्यन्ति सद्गतिम् इत्युक्त्वा तान् समादाय इन्द्रसेनेन पूजितौ पुनर्द्वारवती मेत्य मातुः पुत्रान् यच्छतागम् ताम् दृष्ट्वा बालकान् देवी पुत्रस्नेहस्तुतस्तनी परिशुज्याङ्कमारोप्य मूर्ध्य जिघ्रत् अभीष्टसः अपागजत् स्थलम् त्रेता सुतस्पर्श परिप्लुता मोहिता माघजा विष्णोः यजा सृष्टि प्रवर्तते पीत्वामृतम् प्रयप्तस्यः पीतशेषम् गताभृतः नारायणाङ्कसंस्पर्श प्रतिलब्धात्पदर्शनाः ते नमस्कृत्य गोविन्दम् देविकीम् पितरम् बलम् मिषताम् सर्वभूतानाम् यजुर्धाम दिवौघसाम् तम् दृष्ट्वा देविकी देवि सुतागमन निर्गमम् मेने सुविस्मिता मायाम् कृष्णस्य रचिताम् नृपे एवम् विधान्यद्भुतानि कृष्णस्य परमात्मना वीर्यान्यनन्त वीर्यस्ये सन्त्यनन्तानि भारताग सूत उवाचे यजिदमनशृणोति श्रावयेद्वा मुरारिः चरितमृतकीर्तेः वर्णितम् व्यासपुत्रैः जगदघभिदलम् तद्भक्तसत्कर्णपूरम् भगवति कृतचित्तो गोयाति तत्क्षेमधामे श्रीहरजे नमः।